శుభకార్యాలకు పూజార్ల కోసం వెతుకుతున్నారా? ఇక నుండి అవసరం లేదు. పూజారీస్.com లో అతి తక్కువ ధరలకే పూజార్లను ముందే బుక్ చేసుకోండి. వెంటనే కాల్ చేయండి. రం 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 రక్తవర్ణం దినకరవదనం తీక్ష్ణదంష్ట్రాకరాళం రం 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 రమ్యతేజం గిరిచలనకరం కీర్తిపంచాదివక్త్రం రం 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 రాజయోగం సకలశుభనిధిం సప్తబేతాళభేద్యం రం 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 రాక్షసాంతం సకలదిశయసం రామదూతం నమామి. ఖం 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 ఖడ్గహస్తం విషజ్వరహరణం వేద వేదాంగదీపం ఖం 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 ఖడ్గరూపం త్రిభువన నిలయం దేవతాసు ప్రకాశ ఖం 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 కల్పవృక్షం మణిమయమకుటం మాయమాయా స్వరూపం ఖం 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 కాలచక్రం సకల దిశయసం రామదూతం నమామి. ఇం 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 ఇంద్రవంద్యం జలనిధి కలనం సౌమ్య సామ్రాజ్యలాభం ఇం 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 సిద్ధయోగం నతజన సదయం ఆర్యపూజార్చితాంగం ఇం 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 సింహనాదం అమృతకరతలం ఆది అంత్యప్రకాశం ఇం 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 చిత్స్వరూపం సకల దిశయసం రామదూతం నమామి. సం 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 సాక్షిరూపం వికసితవదనం పింగళాక్షం సురక్షం సం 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 సత్యగీతం సకలమునిస్తుతం శాస్త్ర సంపత్కరీయం సం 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 సామవేదం నిపుణ సులలితం నిత్యతత్వస్వరూపం సం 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 సావధానం సకల దిశయసం రామదూతం నమామి. హం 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 హంసరూపం స్ఫుట వికటముఖం సూక్ష్మ సూక్ష్మావతారం హం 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 అంతరాత్మం రవిశశి నయనం రమ్య గంభీర భీమం హం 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 అట్టహాసం సురవర నిలయం ఊర్ధ్వరోమం కరాళం హం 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 హంస హంసం సకల దిశయసం రామదూతం నమామి. రం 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 రక్తవర్ణం దినకరవదనం తీక్ష్ణదంష్ట్రాకరాళం రం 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 రమ్యతేజం గిరిచలనకరం కీర్తిపంచాదివక్త్రం రం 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 రాజయోగం సకలశుభనిధిం సప్తబేతాళభేద్యం రం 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 రాక్షసాంతం సకల దిశయసం రామదూతం నమామి. ఖం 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 ఖడ్గహస్తం విషజ్వరహరణం వేద వేదాంగదీపం ఖం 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 ఖడ్గరూపం త్రిభువన నిలయం దేవతాసు ప్రకాశ ఖం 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 కల్పవృక్షం మణిమయమకుటం మాయమాయా స్వరూపం ఖం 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 కాలచక్రం సకల దిశయసం రామదూతం నమామి.
इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम्
हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् खं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश
खं खं कं कल्पवृक्षं मणिमयमकुटं माया स्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंस हंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं खं कं कल्पवृक्षं मणिमयमकुटं माया स्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि
हंसरूपं स्फुटविकटमुखं सूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं हंसं सकलदिशयसं रामदूतं नमामि रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं खड्गहस्तं विषज्वरहरणं वेदाङ्गदीपम् खं खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश खं कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् कं कालचक्रं सकलदिशयसं रामदूतं नमामि इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं सावधानं सकलदिशयसं रामदूतं नमामि हं हंसरूपं स्फुटविकटमुखं सूक्ष्मावतारम् हं अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं हंसं सकलदिशयसं रामदूतं नमामि रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं राक्षसान्तं सकलदिशयसं रामदूतं नमामि
खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश्य खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलदिशयसं रामदूतं नमामि हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयसं रामदूतं नमामि रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तबेतालभेद्यम् रं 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 राक्षसान्तं सकलदिशयसं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाश्य खं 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 कल्पवृक्षं मणिमयमकुटं मायास्वरूपम् कं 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 कालचक्रं सकलदिशयसं रामदूतं नमामि इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयसं रामदूतं नमामि सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम्
సం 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 సామవేదం నిపుణ సులలితం నిత్యతత్వస్వరూపం సం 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 సావధానం సకల దిశయసం రామదూతం నమామి హం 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 హంసరూపం స్ఫుట వికటముఖం సూక్ష్మ సూక్ష్మావతారం హం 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 అంతరాత్మం రవిశశి నయనం రమ్య గంభీర భీమం హం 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 అట్టహాసం సురవర నిలయం ఊర్ధ్వరోమం కరాళం హం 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 హంస హంసం సకల దిశయసం రామదూతం నమామి